ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान उर्वे भवातोकायतनया यशंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यपिता तनूनाम् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सदस्तात् स नः परुषदति दुर्गाणि विश्वाक्षामग्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्य अध्वरेषु सनाच्च होतानव्यश्च सस्थि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान उर्वे भवातोकायतनया यशंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यपिता तनूनाम् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सदस्तात् स नः परुषदति दुर्गाणि विश्वाक्षामग्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्य अध्वरेषु सनाच्च होतानव्यश्च सस्थि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।